येनाक्षरसमां नाजमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरतां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अथ चतुर्थाध्याये चतुर्थः पादः। स्नेह राम राम महोदय। राम शकटादन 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 एकं क्षणं स्क्रीन् दृश्यते किल? न न दृश्यते महोदय। इदानीं आम् दृश्यते। आं दृश्यते। शकटादन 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 हलसीराट्ठक हलसीराठक हलसीराठक संज्ञायाञ्जन्याः संज्ञायां जन्याः संज्ञायां जन्याः विधत्यधनुषा विध्यत्यधनुषा विध्यत्यधनुषा धनगणं लब्धा धनगणं लब्ध्वा धनगणं लब्ध्वा तत्र लब्धा इति अस्ति, लब्ध्वा इति न। धनगणं लब्धा धनगणं लब्धा अन्नान्नः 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 वशङ्गतः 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 पदमस्मिन् दृश्यम् पदमस्मिन् दृश्यं पदमस्मिन् दृश्यं मूलमस्याबर्हि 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 संज्ञायान्धेनुष्या संज्ञायां धेनुष्या संज्ञायां धेनुष्या गृहपतिना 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 संयुक्तेऽञः संयुक्तेऽन्यः संयुक्तेऽन्यः नौवयोधर्म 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 विषमूलमूलसीता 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 तुलाभ्यस्तार्यतुल्य महोदय we can't see your screen. एकं क्षणं। इदानीं दृश्यते। तुलाभ्यस्ता सीता तुलाभ्यस्तार्यतुल्य सीतातुलाभ्यस्तार्यतुल्य सीतातुलाभ्यस्तार्यतुल्य प्राप्यवध्या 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 अनाम्यसमसमित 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 सम्मितेषु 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 नौवयोधर्मविषमूल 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 मूलसीतातुलाभ्यस्तार्यतुल्य मूलसीतातुलाभ्यस्तार्यतुल्य मूलसीतातुलाभ्यस्तार्यतुल्य
प्राप्यवध्यानाम्य प्राप्यवध्यानाम्य समसमितसम्मितेषु समसमितसम्मितेषु धर्मपथ्यर्थ धर्मपथ्यर्थ न्यायादनपेते न्यायादनपेते छन्दसो निर्मिते छन्दसो निर्मिते उरसोञ्च उरसोञ्च हृदयस्य प्रियः हृदयस्य प्रियः बन्धने चर्षौ मतजनहलात् मतजनहलात् करणजल्पकर्षेषु करणजल्पकर्षेषु तत्र साधुः प्रतिजनादिभ्यः खञ् भक्ताण्णः परिषदोऽण्यः कथादिभ्यष्टक् गुडादिभ्यष्टन् पथ्यतिथि वसति स्वपतेर्ढन् सभायायः ढश्छन्दसि समानतीर्थे वासी समानोदरे शयितः ओचोदात्तः सोदराद्यः भवेच्छन्दसि पाथो नदीभ्याण्ड्यन् वेशन्त हिमवद्भ्यामण् स्रोतसो विभाषा ड्यड्यौ सगर्भसयूथ सनुताद्यन् तुग्राद्घन् अग्राद्यत्
अग्राद्यत घच्छौ च घच्छौ च समुद्राभ्राद्भः समुद्राभ्राद्खः बर्हिषि दत्तम् बर्हिषि दत्तम् दूतस्य भागकर्मणि दूतस्य भागकर्मणि कर्मणि इति दीर्घः अस्ति दूतस्य भागकर्मणि धन्यवादः विहान् रक्षो यातूनाम् रक्षो यातूनां हननि हननि रेवती जगति रेवती जगति भविष्याभ्यः प्रशस्ये हविष्याभ्यः प्रशस्ये असुरस्य स्वम् असुरस्य स्वम् मायायामण् मायायामण् तद्वानासामुपधानः तद्वानासामुपधानः मन्त्र इतीष्टकासु मन्त्र इतीष्टकासु लुप्तमतोः लुक्चमतोः अश्विनामण् अश्विनामण् क्षमताम् अश्विमानन् वयस्यासु मूर्ध्नो मतुप् वयस्यासु मूर्ध्नो मतुप् मत्वर्थे मासतन्वोः मत्वर्थे मासतन्वोः मधोर्ण्यच मधोर्ण्यच ओजसोहनि ओजसोहनि यत्खौ यत्खौ द्वेषो यशः वेशो यशः आदेर्भगात्यल् आदेर्भगाद्यल् खच खच पूर्वैः कृतमिनयौ च पूर्वैः कृतमिनयौ च अद्भिः संस्कृतम् अद्भिः संस्कृतम् सहस्रेण संमितौघः सहस्रेण संमितौघः मतौ च सोममर्हति यः सोममर्हति यः मये च मधोः वसोः समूहे च नक्षत्राद्खः नक्षत्राद्खः
सर्वदेवात्तातिल् सर्वदेवात्तातिल् शिवशमरिष्टस्य करे शिवशमरिष्टस्य करे भावे च प्राग्वहतेरपमित्यधर्मम् शीलं हलपरिषदः रक्षो नक्षत्राच्चत्वारि इति पाणिनीयसूत्रपाठे चतुर्थाध्याये चतुर्थः पादः। धन्यवादाः स्नेहादिहं च संयुक्तम्। Now we'll continue with the practice session. ये केऽपि वक्तुम् इच्छन्ति चेत् कृपया हस्तमुन्नयन्तु. Kindly raise your hand if you wish to tell. श्रूयते वा? श्रूयते वा? श्रूयते वा? सम्पूर्णं भगिनि। नमस्कारः महोदय। नमस्कारः। अथ पाणिनीयसूत्रपाठे चतुर्थाध्याये चतुर्थः पादः। प्राग्वहतेष्ठक् तेन देदीव्यति कनति जयति जितं संस्कृतं कुलतखोपदादन् तरति गोपुच्छाटं नौ न नौत्वयचष्ठन् चरति द्व्यचष् अस्तु नौद्व्यचष्ठन् चरति द्व्यचष्ठन् चरति आकर्षात् ष्ठल् पर्पादिभ्यक्षन् स्वगणाटञ्च वेतनादिभ्यो जीवति वस्नक्रिय विकर्ण विक्रियाट् टन् आयुधाच्छ हरत् युत् संगादिभ्यः वस्त्रादिभ्यः षन्। महोदय विभाषा विवादात् कुटिलिकायाः निर्वृत्तो अक्षद्यूथादिभ्यः कृत्रेर्मं नित्यम् अपमित्य कित्रेर्मं नित्यम् अपमित्यायाचिताभ्यां कखनौ संसृष्टे। धन्यवादः महोदय। भाग्यलक्ष्मी भगिनी। नमस्कारः महोदय। नमस्कारः।
अपमित्ययाचिताभ्यां कक्कनौ संसृष्टे चूर्णादिनिः लवणाल्लुक् मुद्गाधण् व्यञ्जनैरुपसिक्ते ओजस्तहोऽम्बसा वर्तते पूर्वमीपलोमकूलं परिमुखं च प्रयच्छति गर्ह्यम् कुसीददशैकादशाष्टंष्टचौ पुञ्चति रक्षति शब्ददर्दुरं करोति पक्षिमत्स्य मृगान् हन्ति परिपन्थं च तिष्ठति माथोत्तरपदपदव्यनुपदं धावति आक्रन्दाट्ठं च पदोत्तरपदं गृह्णाति प्रतिकण्ठार्तललामं च धर्मं चरति प्रतिपथमेति टंश्च अलमु महोदय समौ धन्यवादाः सम्यक् उक्तं नेक्स्ट् सुब्बराव महोदय Namaskara Mahodaya. From 41, sir. yes महोदय Yes, sir. Dharmam charati pratipathameti tamscha samavayan samavaiti parishadonyaha senaya va sangyayam lalata kukutyau pashyati tasya dharmyam अन्महिष्यादिभ्यः ऋतोन् अवक्रयः तदस्य पण्यं लवणाट्टन् किशरादिभ्यष्टन् शलालुनोऽन्यतरस्यां शिल्पं मड्डुकजर्जरादनन्यतरस्यां प्रहरणं परश्वदाट्ठं च शक्ति यष्ट्योरीकको स्क्रीन थोड़ा ऊपर शक्ति यष्ट्योरीकको अस्ति नास्ति दिष्टं मतिः शीलं क्षत्रादिभ्योऽन्नः कर्माध्ययने वृत्तं धन्यवादः ओके महोदय नमस्कारः नमः सर्वेभ्यः। शीलं क्षत्रादिभ्योऽन्नः कर्माध्ययने वृत्तं बहुवच्च पूर्वपदार्थैः हितं भक्षाः तदस्मै दीयते नियुक्तं श्राणामासौ दनाट्टिठन भक्तादनन्यतरस्यां तत्र नियुक्तः अगारान्ताट्ठन अध्यायिन्यदेशकालात् कठिनान्तत् प्रसत्तार संस्थानेषु व्यवहरति निकटे वसति आवस्थात् स्थल प्रागिदताद्यत हाँ अच्छा ग अस्ति प्रागिताद्यत तद्वहति रथयुगप्रासङ्गं दूरो यट्ठको खः सर्वदूरात् एकदूराल्लुक्च शकटादण हलसिराट्ठक संज्ञायां जन्याः धन्यवादः। नमस्कारः आचार्य। नमस्कारः। प्राग्वहतेष्ठक् तेन दीव्यति खनति जयति जितं संस्कृतं
कुलत्थकोपधादन् तरति गोपुच्छाट्टै नवोद्व्यचष्टन् चरति आकर्षात्ष्ठल् पर्पादिभ्यष्टन् श्वगणाट्टै च वेतनादिभ्यो जीवति वस्नक्रयविक्रयाट्टन् आयुधाच्छ च हरत्युत्सङ्गादिभ्यः भस्त्रादिभ्यष्टन् विभाषा विवधवीवधात् अण्कुटिलिकायाः निर्वृत्तेक्षद्यूतादिभ्यः प्रेर्मं नित्यम् अपमित्ययाचिताभ्यां कक्कनौ। धन्यवादः महोदय। श्यामला श्यामला भगिनी अस्ति वा? नमस्ते महोदय। अपमित्ययाचिताभ्यां कक्कनौ संसृष्टे चूर्णादिनिः लवणाल्लुक् मुद्गादण् व्यञ्जनैरुपसिक्ते ओजस्सहोम बसावर्तते तत्प्रत्यनुपूर्वमीपलोमकूलं परिमुखं च प्रयच्छति प्रयच्छति गर्ह्यं कुसीदशैकादशात् तंष्ठौ उञ्छति रक्षति शब्ददर्दुरं करोति पक्षिमत्स्य मृगान् हन्ति परिपन्थं च तिष्ठति माथोत्तरपदव्यनुपदं धावति। किञ्चित् उपरि करोतु। आक्रन्दाष्टं च पदोत्तरपदं गृह्णाति प्रतिकण्ठार्थललामञ्च धर्मं चरति प्रतिपथमेति ठञ्च। उपरि करोतु। धन्यवादः। सुजाता। नमस्ते महोदय। धर्मं चरति प्रतिपथमेति ठंश्च समवायान् समवैति परिषदोऽन्यः सेनायाव संज्ञायान् ललाटकुट्यौ पश्यति तस्य धर्म्यम् अण्महिष्यादिभ्यः ऋतोञ् अवक्रयः तदस्य पण्यं लवणाट्ठै किशरादिभ्यष्ठन् शलालुनोऽन्यतरस्यां शिल्पं मड्डुकजर्जरादनन्यतरस्यां प्रहरणं परश्वधाट्टै च शक्तियष्ट्योरीकक् अस्ति नास्ति दिष्टं मतिः शीलं छत्रादिभ्यो नः कर्माध्ययने वृत्तं बह्वच् पूर्वपदाट्ठच हितं भक्षाः तदस्मै दीयते नियुक्तं श्राणामांसौदनाठिठन् भक्तादनन्यतरस्यां तत्र नियुक्तः अगारान्ताठन् अध्यायी। धन्यवाद। पद्मावती।
61. 61 शीलं चत्रादिभ्यो नः कर्माध्ययने वृत्तं बह्वपूर्वपदार्थच हितं भक्षाः तदस्मै दीयते नियुक्तं श्राणामांसौदानाटिठन् भक्तादनन्यतरस्यां तत्र नियुक्तः अगारान्ताठन् अध्यायिन्यदेशकालात् कठिनान्तप्रस्तारसंस्थानेषु व्यवहरति निकटे वसति आवसतात् स्थल् प्राग्हिताद्यत् तद्वहति रथयुगप्रासङ्गम् धूरो यड्ढको कः सर्वधुरात् एकदुराल्लुच्चा शकटादण् हलसीराट्ठक् संज्ञायां जन्याः तावत्पर्यन्तमेव न महोदय संज्ञा धन्यवादः नमस्कारः महोदय प्राग्वहतेष्टक् तेन दीव्यति खनति जयति जितं संस्कृतं कुलत्थकोपदादन तरति गोपुच्छाद् नौद्व्यचष्टन् चरति आकर्षात्ष्टल् पर्पादिभ्यष्टन् श्वगनाढ्यञ्च वेतनादिभ्यो जीवति वस्नक्रयविक्रयाढ्यन् आयुधाच्च हरत्युत्सङ्गादिभ्यः वस्त्रादिभ्यष्टन् विभाषा विवदवीवधात् अण्कुटिलिकायाः निर्वृत्ते अक्षद्यूतादिभ्यः त्रैर्मं नित्यम् अपमित्य. Anyone else who would like to chant? Can you raise your hand? Anyone else? नमस्ते महोदय। नमस्ते। अपमित्ययाचिताभ्यां कक्कनौ संसृष्टे चूर्णादिनिः लवणाल्लुक मुद्गादन व्यञ्जनैरुपसिक्ते महोदय कृपया उपरि ओजस्सहोंभसा वर्तते तत्प्रत्यनुपूर्वमीपलोमकूलं परिमुखं च प्रयच्छति गर्ह्यम् उसीदशेकादशात्स्तनौ उञ्छति रक्षति शब्ददर्दुरं करोति कक्षिमत्स्य मृगान् हन्ति परिपन्थं च तिष्ठति माथोत्तरपदव्यनुपदं धावति आक्रन्दाढ्यं पदोत्तरपदं गृह्णाति आक्रन्दाढ्यं च पदोत्तरपदं गृह्णाति प्रतिकण्ठार्थललामं च धर्मं चरति। धन्यवाद। लंका सूर्य। नमस्ते महोदय। नमस्ते। धर्मं चरति प्रतिपदमेति च समवायान् समवैति परिषदोऽन्यः सेनाया वा किञ्चित् उपरि करोतु। सेनायां वा संज्ञायां ललटकुक्कुठ्योपश्यति तस्य धर्म्यम् अन्महिष्यादिभ्यः ऋतोन् अवक्रयः तदस्य पण्यं लवणाठै
किशरादिभ्यष्टन् शालालुनोन्यतरस्यां शिल्पं जज्झरादन्यतरस्यां प्रहरणं जरादनन्यतरस्यां मड्डुकजज्जरादनन्यतरस्यां प्रहरणं परश्वदाट्ठञ्च शक्तियष्ट्योरीकक् अस्ति नास्ति दिष्टं मतिः शीलं छत्रादिभ्यो नः कर्माध्ययने वृत्तं। धन्यवादः। Next, does anyone else want to tell? Can you raise your hand? अहं वदामि। छत्रादिभ्यो नः कर्माध्ययने वृत्तं बहुवच् पूर्वपदार्थं हितं बहुवच् पूर्वपदार्थं हितं वक्षाः तदस्मै दीयते नियुक्तं शाणामांसौधनाटिटन् Mamsaudana, there is no Mahaprana there. Okay. There is Mahaprana. Done. Okay. Shana mamsaudhanaटिटन् भक्तादन्यतरस्यां तत्र नियुक्तः अगारान्तार्थन् अध्यायिन्यदेशकालात् कठिनान्त प्रस्तार संस्थानेषु व्यवहरति निकटे वसति आवसत्फात् स्टल प्राग्धिदाध्यत् नेक्स्ट तद्वहति रथयुग प्रासंगम दुरो यड कौ सर्वधुरात् एक धुराल्लुक् शकटादन् अलसीराठक संज्ञायां जन्या। धन्यवाद। Anyone else? Anyone else would like to recite? If there's no one else, we can end the class here. Sriranjani Mohan Raman. महोदय आरम्भतः वदनीयं भगिनि। 41 वक्तुं शक्यते। प्रथमं 41। ओके। धर्मं चरति प्रतिपथमेति तञ्च समवायान् समवैति परिषदोऽन्यः सेनाया वा संज्ञायां ललाटकुक्कुट्यौ पश्यति तस्य धर्म्यम् महिष्यादिभ्यः ऋतोऽन्य अवक्रयः तदस्य पण्यम् लवनाट्टन् किशरादिभ्यष्टन् शलालुनोऽनन्यतरस्यां शिल्पं
मड्डुखज्जरादन्यतरस्यां प्रहरणं परस्वधादञ् शक्ति अष्टौरीकक अस्तिनास्ति तिष्ठं मतिः शीलं छत्रादिभ्यो नः कर्मध्ययने वृत्तं बह्व्यच् पूर्वपदात् टच हितं बक्षाः। अस्तु महोदय, अहं प्रथमतः न वदनीयं भगिनि। शक्यते, अनन्तरम् अग्रिमकक्षायां वदतु। अस्तु अस्तु महोदय, इंटरनेट फेल्यूर् तः मम किञ्चित् वर्गः न कृतं भगिनि। अस्तु, चिन्ता नास्ति, रेकार्डिङ्ग् अस्ति, द्रष्टुं शक्यते। IKS वर्गे अपि तस्यापि रेकार्डिङ्ग् अस्ति। बहवः इंटरनेट प्रॉब्लम भवति। अस्तु, धन्यवादः। अस्तु। Anyone else who would like to chant? Can you raise your hand? Let me give a link. Today's session would सर्वेभ्यः धन्यवादाः। लोकाः समस्ताः सुखिनो भवन्तु। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनिः। धन्यवादः। धन्यवादः महोदय। धन्यवादः। धन्यवादः।